श्रीकेवल्याष्टकम् मधुरं मधुरेभ्योऽपि मङ्गलेभ्योऽपि मङ्गलम् पावनं पावनेभ्योऽपि हरेर्नामैव केवलम् आब्रह्मस्तम्भपर्यन्तम् सर्वं मायामयं जगत् सत्यं सत्यं पुनः सत्यं हरेर्नामैव केवलम् स गुरु स पिता चापि सा माता बान्धवोऽपि सः शिक्षये चेत् सदा स्मर्तुम् हरेर्नामैव केवलम् निःश्वासेन हि विश्वासः कदा रुद्धो भविष्यति कीर्तनीयमतो बाल्यात् हरिर्नामैव केवलम् हरिः सदा वसे तत्र यत्र भागवता जनाः गायन्ति भक्तिभावेन हरिर्नामैव केवलम् अहो दुःखं महादुःखं दुःखाद् दुःखतरं यतः काचार्तं विस्मृतं रत्नं हरिर्नामैव केवलम् दीयतां दीयतां कर्णो नीयतां नीयतां वचः गीयतां गीयतां नित्यं हरिर्नामैव केवलम् त्रिणीकृत्य जगत्सर्वं राजते सकलोपरि चिदानन्दमयं शुद्धं हरिर्नामैव केवलम् इति श्री केवल्याष्टकम् सम्पूर्णम्।